रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं पुंसां महापातकनाशनं यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम्। नमोस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै। नमोस्तु रुद्रेन्द्रयमानिलेभ्यः नमोस्तु चन्द्रार्कमरुद्गणेभ्यः। श्रीगुरुभ्यो नमः। परम सम्मान्याः संस्कृत भारत पटलस्य संवाहकाः आचार्याः झामहाभागाः अस्मिन् पटले समुपस्थिताः सर्वेपि विद्वांसः पुनः अद्य अहं भवतां समक्षम् उपस्थितोऽस्मि। शेखरस्थकारकप्रकरणम् आश्रित्य इदानीम् अस्माभिः व्याख्यानं क्रियते। श्रीमन्तः जानन्त्येव यत् शेखरस्थं कारकप्रकरणम् अत्यन्तं गभीरं। शेखरे च याः पङ्क्तयः समागताः तासां पङ्क्तीनां विस्फोरणम् अत्यन्तं कठिनं। तथापि परमेश्वरस्य साहाय्येन जगदम्बायाः कृपया च भवतां पुरतः अहं यथा सामर्थ्यं शेखरस्य व्याख्यानम् उपस्थापयामि। ह्यः अस्माभिः प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रे प्रथमा इति सूत्रस्थ परिमाणग्रहणस्य वचनग्रहणस्य विवेचनं मया विहितं। परिमाणग्रहणे प्राचीनमतं किमासीत् नव्यमतं किमासीत् एतत् सर्वं सुस्पष्टतया मया व्याख्यातं। वचनग्रहणे प्राचीनमतं किम् आसीत् तथापि नव्यमत विवेचनशैली कीदृशी एतत् सर्वम् अत्र आगतमासीत् ह्यः। अद्य मम व्याख्यानस्य विषयः पुनः प्रातिपदिकार्थलिङ्गपरिमाणवचने मात्रे प्रथमा इत्यस्मिन् सूत्रघटक मात्रग्रहणस्य प्रयोजनविषयः मम व्याख्यानविषयः अद्य। यतो हि भवन्तः जानन्ति एव यत् मात्रग्रहणस्य प्रत्येकम् अभिसम्बन्धः मात्रपदार्थस्य प्रत्येकम् अभिसम्बन्धः प्रातिपदिकार्थमात्रे लिङ्गमात्रे परिमाणमात्रे वचनमात्रे यदि एतादृशस्य मात्रपदार्थस्य प्रत्येकं तावदभिसम्बन्धः तर्हि एतस्य सूत्रघटकस्य मात्रग्रहणस्य शेखरदिशा प्रयोजनं किमस्ति। किं शेखरकारः चिन्तयति यत् अत्र सूत्रे यदि मात्रग्रहणं न स्यात् तदा का क्षतिः। यदि मात्रग्रहणस्य लाभः अन्येन केनचित् उपायेन स्यात् तदा अत्र सूत्रे मात्रग्रहणस्य किं प्रयोजनं। प्रथमं तावत् प्रयोजननिरूपणात् पूर्वं मात्रग्रहणस्य अर्थः एवकारः। प्रातिपदिकार्थे एव लिङ्गमात्राद्याधिक्ये एव एतद्दिशा तत्र मात् एवकारस्य प्रत्येकम् अभिसम्बन्धः। अतएव वचनान्येव इत्याकारक विग्रहः समासे अस्माभिः कृतः। यदि प्रातिपदिकार्थे एव इत्यस्य विवरणं प्रातिपदिकार्थमात्रं तस्मिन् प्रातिपदिकार्थमात्रे तर्हि प्रातिपदिकार्थे एव इति कथने एवकारस्य किं प्रयोजनम् इति आगच्छति। मात्रग्रहणस्य किं प्रयोजनम् इत्यर्थः इति कथने तु एवकारस्य किं प्रयोजनं प्रातिपदिकार्थे एव इति कथनस्य उपयोगः कः। यदि चिन्तनं कुर्मः तदा आगच्छति मात्रग्रहणस्य प्रयोजनं कर्माद्याधिक्ये प्रथमा न स्यात्। कर्माद्याधिक्ये प्रथमा न स्यात्। यत्र संबोधनाधिक्यं
कर्मत्वाद्याधिक्यम तत्र प्रथमा न स्यात् तदर्थम केवलं प्रातिपदिकार्थ सत्वेव प्रथमा स्यात्। यदि कर्मत्वादिकं संबोधनादिकं च यदि प्रातिपदिकार्थापेक्षया अधिकं भाषते तत्र प्रथमा न स्यात् तदर्थम मात्र ग्रहणम। अन्यथा प्रातिपदिकार्थस्य सर्वत्र सत्वात् यथा हे राम अत्रापि प्रातिपदिकार्थः, कटं करोति अत्रापि कटपदेन उपस्थापितः भवति प्रातिपदिकार्थः, किंतु हे राम इत्यादौ संबोधनस्य आधिक्यं, कटं करोति इत्यादौ कटकटत्व पुंस्तस्य प्रातिपदिकार्थस्य सत्वेपि आहोसित कटकटत्व पुंस्तस्य आधिक्येपि कटकटत्व इत्याकारक प्रवृत्ति निमित्तदाश्रयातिरिक्तस्य पुंस्तस्य सत्वेपि तत्रापि लिंगाधिक्यात् प्रातिपदिकार्थे प्रथमा प्राप्ता। संबोधनेपि हे राम इत्यत्रापि राम रामत्व पुंस्तस्य सत्वात् लिंगाधिक्ये नागे स्मते प्रथमा प्राप्ता। तर्हि सर्वत्रापि प्रथमा प्राप्ता तत्र प्रथमा न स्यात् तदर्थं तावद् मात्र ग्रहणं। यत् संबोधनाधिक्ये प्रथमा न प्राप्ता कर्मात्वाद्याधिक्ये च प्रथमा न प्राप्ता अतएव तत्र कर्मणि द्वितीया संबोधने च इत्याकारकं सूत्रं चरितार्थं भवति। अन्यथा सर्वत्रापि यत्र कुत्रापि प्रातिपदिकं श्रूयते तत्र सर्वत्रापि प्रातिपदिकार्थस्य उपस्थितिः। यदि प्रातिपदिकार्थः अवच्छेदावच्छेदेन सर्वेषु कारकेषु सर्वत्र भासते तदा सर्वत्रापि प्रथमा प्राप्ता भविष्यति। अतः सर्वत्र प्रथमा न स्यात्, प्रथमायाः प्राप्तिः न स्यात्। विषय विभेदः यथा स्यात् तदर्थं मात्र ग्रहणं कृतमस्ति। कर्मत्वाद्याधिक्यस्य संबोधनाधिक्यस्य च व्यावृत्त्यर्थं मात्र ग्रहणं कृतमस्ति इति मात्रग्रहणस्य आदौ इदं प्रयोजनं जातम्। किंतु कर्मत्वाद्याधिक्ये संबोधनाधिक्ये च प्रथमा स्वयमेव प्राप्ता न भविष्यति। कथम्? इदं सूत्रं प्रातिपदिकार्थ लिंग परिमाण वचन मात्रे सूत्रं कर्मणि द्वितीया वा सूत्रं विभक्ति विधायकानि यावन्ति सूत्राणि सन्ति तावन्ति सर्वाण्यपि सूत्राणि नियमपराणि सन्ति। नियामकानि इदं सूत्राणि सन्ति। कर्मणि द्वितीया इत्यपि नियंत्रयति यतो हि कर्मणि द्वितीया सूत्रं द्यर्थं। कथं? सौजस्मौट् इति सामान्येन सूत्रेण कर्मणि द्वितीया सिद्धा एवंच सौजस्मौट् इत्यस्मिन् सूत्रे ज्ञाप्रातिपदिकात् इत्येतत् सूत्रघटक प्रातिपदिकात् इत्यस्य अधिकारः। तर्हि प्रातिपदिकात् सामान्यतया सर्वाः विभक्तयः आगमिष्यन्ति कस्मिन् अर्थे? प्रातिपदिकार्थे कर्मात् तदतिरिक्ते कर्मत्वाद्यर्थे। तर्हि कर्मणि अर्थे करणे अर्थे प्रातिपदिकार्थे सौजस्मौट् इति सामान्य सूत्रेण विभक्तीनाम् उत्पत्तिः विभक्तयश्च सिद्धाः। तत्र किमर्थं कर्मणि द्वितीया सूत्रं किमर्थं च तावत् प्रातिपदिकार्थित सूत्रं? तदा इदं सूत्रं व्यर्थं सत् नियंत्रयति। प्रातिपदिकार्थे एव प्रथमा कर्मण्येव द्वितीया इति नियन्त्रणं भवति, नियमः आगच्छति। तर्हि एवकारः नियमादागतः। यदर्थं यद्बोधनार्थं मात्र ग्रहणमासीत् यत् प्रातिपदिकार्थे एव प्रथमा तदतिरिक्ते प्रथमा न स्यात्, कर्मण्येव द्वितीया तदतिरिक्ते द्वितीया न स्यात्। तर्हि एवकारस्य लाभः नियमात् भविष्यति। यथा कृतद्धिः समासाश्चित्यस्मिन् सूत्रे समासग्रहणं पूर्वसूत्रं नियन्त्रयति समासस्यैव तथैव सौजस्मौट् इति सामान्येन सूत्रेण प्रातिपदिकार्थे कर्माद्यर्थे सर्वत्रापि पंचकं प्रातिपदिकार्थः इति पक्षे सौजस्मौट् इति सामान्य सूत्रेण कर्माद्यर्थे विभक्तिः सिद्धा प्रातिपदिकार्थे च विभक्तिः सिद्धा सर्वत्रापि विभक्तिः सिद्धा। किमर्थं विभक्ति विधायकानि एतस्मिन् अर्थे विभक्ति विधायकानि सूत्राणि? तदा एतानि सूत्राणि व्यर्थानि व्यर्थीभूय इमानि सूत्राणि नियन्त्रयन्ति। यत् प्रातिपदिकार्थे एव प्रथमा कर्मण्येव द्वितीया करणे एव तृतीया एतादृशं नियन्त्रणं। तर्हि नियमादेव एवकारः लब्धः सूत्रे एवकारार्थकः एवकारार्थकं मात्रग्रहणं किमर्थम् इति चेत् प्रश्नः। तदेव इदानीं शेखरे कथयति। शेखरकारस्य इदं तात्पर्यं यदि प्रातिपदिकार्थमात्रे प्रथमा प्रातिपदिकार्थपदेन प्रवृत्तिनिमित्त तदाश्रयस्यैव ग्रहणं तर्हि रामौ इत्यादौ प्रथमा न स्यात्। प्रवृत्तिनिमित्त तदाश्रयातिरिक्तस्य संख्यायाः दुत्वादेः अधिकस्य सत्वात् इति आदौ शेखरकारेण उक्तम्।
रामौ इत्यत्र रामः इति औत्सर्गिकम् एकवचनं भविष्यति चेत् अतएव उदाहरति रामौ रामौ इत्यादौ संख्याधिक्ये प्रथमा न स्यात् इति शेखरस्य पंक्तिः शेखरीयं वाक्यम् रामौ इत्यादौ संख्याधिक्ये कथं प्रथमा कथं मात्रग्रहणम् अस्ति सूत्रे एवकारस्य लाभः अस्ति सूत्रे प्रातिपदिकार्थे एव प्रथमा प्रातिपदिकार्थस्तु प्रवृत्ति निमित्त तदाश्रयः तदतिरिक्तः केवलं सोढव्यं चेत् तदतिरिक्तं केवलं सोढव्यं चेत् केवलं लिंगमेव सोढव्यं न ततोप्यधिकं किमपि सोढव्यं संख्यायाः सहनं कर्तुं न शक्यते न संख्या सह्यते अस्माभिः मात्रग्रहणस्य सत्वात् तर्हि मात्रग्रहणात् संख्यायाः व्यावृत्तिः लिंगस्य व्यावृत्तिः न भवति सूत्रे लिंगग्रहणस्य सत्वात् अतः लिंगग्रहणसत्वात् केवलं लिंगाधिक्ये प्रथमा सोढव्या संख्याधिक्ये प्रथमा सोढव्या नास्ति यतो हि वचनग्रहणस्य प्रयोजनम् उक्तार्थानाम् अप्रयोगः इति न्यायस्य बाधनाय वर्तते न संख्याधिक्ये प्रथमा विधानाय शेखरस्य हार्दं किमस्ति प्रथमं तावत् शेखरकारः मात्रग्रहणस्य व्यावर्त्यं विचारयति यदि मात्रग्रहणम् अस्ति तदा कुत्र आदौ दोषः इति कथयति तदा रामौ इत्यादौ प्रथमा न स्यात् कथं संख्यायाः अधिकस्य सत्वात् लिंगस्य अधिकस्य सत्वं तावत् सोढव्यं कथं सूत्रे लिंगग्रहणं वर्तते परिमाणवशात् परिमाणग्रहणसामर्थ्यात् तत्र परिमाणस्य आधिक्यं सोढव्यं वचनग्रहणस्य इदं प्रयोजनं यद् उक्तार्थानां न्यायस्य बाधा स्यात् एवञ्च विभक्तिः आगच्छेत् अनुवादिका विभक्ति आगच्छेत् न संख्याधिक्ये प्रथमा विधानाय वचनग्रहणं तर्हि रामौ इत्यादौ कृष्णौ इत्यादौ कृष्णत्व पुस्त्वातिरिक्तस्य रामत्व पुस्त्वातिरिक्तस्य संख्यायाः द्वत्वादेः अधिकस्य सत्वात् तत्र प्रातिपदिकार्थे प्रथमा न प्राप्ता इति प्रश्नः तदा इदानीम् उत्तरयति नागेशभट्टः यत् कथयति यत् संख्याधिक्यमपि सोढव्यं यथा लिंगाधिक्यं सोढव्यं परिमाणाधिक्यं सोढव्यं तथैव संख्याधिक्यमपि रामशब्दात् सोढव्यं तर्हि लिंगाधिक्ये कृष्णः श्रीज्ञानं तटः तटी तटम् इत्यादौ लिंगाधिक्यं सोढव्यमित्यत्र मानं सूत्रे लिंगग्रहणं किन्तु रामौ कृष्णौ इत्यत्र संख्याधिक्येऽपि विभक्तिः सोढव्या इत्यत्र किं मानम् इति प्रश्नः विचिन्तयन्तु अत्यन्तं रहस्यतया शेखरकारः अत्र ब्रवीति अत्यन्तं निगूढं रहस्यम् अत्र शेखरे निहितं वर्तते यथा लिंगस्याधिक्ये प्रथमा सिद्धा कथं लिंगग्रहणात् द्रोणः खारीयाळकम् इत्यत्र प्रथमा सिद्धा परिमाणग्रहणात् किन्तु संख्यायाः आधिक्ये कथं प्रथमा भविष्यति यतो हि प्रातिपदिकार्थेतरस्य तत्र सहनं नास्ति मात्रग्रहणात् अतः राम शब्दात् प्रातिपदिकार्थेतरस्य संख्यायाः आधिक्यस्य सत्वे प्रथमा न प्राप्ता कथं प्रथमा भविष्यति रामौ इति अतएव शेखरकारः वदति यत् रामौ इत्यादौ प्रथमा कथं भविष्यति संख्यायाः आधिक्यस्य सत्वे तदा उत्तरयति द्वयोकयोर्वचनैकवचने इदं सूत्रं प्रातिपदिकार्थलिंगपरिमाणवचनमात्रे कर्मण द्वितीया इत्यादिषु सर्वेषु विभक्ति विधायकेषु सूत्रेषु द्वयोकयोर्वचनैकवचने इदं सूत्रं गच्छति यदि गच्छति तर्हि प्रातिपदिकार्थगते एकत्वद्वत्वादि विवक्षायां तत्र प्रथमायाः एकवचनं द्विवचनं बहुवचनम् एवं भवति एवंच कर्मत्वगते एकत्व विवक्षायां द्वितीयायाः एकवचनं कर्मत्वगत द्वत्व विवक्षायां द्वितीयायाः द्विवचनं कर्मत्वगत बहुत्व विवक्षायां द्वितीयायाः बहुवचनम् अतः द्वयोकयोर्वचनैकवचने इति सूत्रस्य वाक्यस्य प्रातिपदिकार्थमात्रे प्रथमा इत्यत्र एकवाक्यतया अन्वयः यदि एकवाक्यतया अन्वयः तदा द्वयोकयोर्वचनैकवचने प्रातिपदिकार्थमात्रे प्रथमा तर्हि द्वयोकयोर्वचनैकवचने प्रातिपदिकार्थमात्रे प्रथमा इति कथने यदि संख्याधिक्ये प्रथमा न स्यात् तदा द्वयोकयोर्वचनैकवचने इत्यत्र एकवाक्यतया अन्वितस्य द्वयोकयोर्वचनैकवचने इत्याकारकस्य वाक्यस्य सर्वथा वैयर्थ्यं स्यात् एतस्य अधिकारस्य सर्वथा वैयर्थ्यापत्तिः स्यात् अतः द्वयोकयोर्वचनैकवचने
इति प्रातिपदिकार्थ मात्रे एक वाक्यतया अन्वितम जद वाक्यम तद वाक्य सामर्थ्येन संख्याधिक्यमपि सोढव्यम। आगत शेखरस्य इदं रहस्यम् यत् संख्यायाः व्यावृत्तिः मात्रग्रहणात् इष्टा नास्ति। यदि संख्यायाः व्यावृत्तिः मात्रग्रहणात् इष्टा स्यात् तदा रामौ कृष्णौ वृक्षौ इत्यादिषु अनेकेषु शब्देषु प्रथमायाः द्वितीयायाश्च उत्पत्तिः न स्यात्। अतः संख्यायाः आधिक्यं सोढव्यं लिंगवत्। लिंगे यथा प्रमाणं लिंगग्रहणं संख्याधिक्ये प्रमाणं द्वयोर्वचनैकवचने इत्याकारकं सूत्रं यत् सूत्रं प्रातिपदिकार्थ मात्रे कर्मण द्वितीया इत्यादिषु गच्छति तत्र कर्मणि इत्यत्र सप्तम्यन्ते प्रातिपदिकार्थे इत्यत्र सप्तम्यन्ते द्वयोकयोः इत्यत्र एकवाक्यतयान्वयः। अतः प्रातिपदिकार्थगते एकत्व विवक्षायां द्वित्व विवक्षामि इति रीत्यान्वयः। तदा एकत्व द्वित्व कथनम् असंगतं स्यात् यदि संख्याया आधिक्ये प्रथमा न स्यात्। अतः एक वाक्यतयान्वितं यत् द्वयोर्वचनैकवचने इत्याकारकं सूत्रं तद सूत्रारंभ सामर्थ्यात् संख्याधिक्यं सोढव्यं यथा लिंगग्रहण सामर्थ्यात् अत्र सामर्थ्यं वर्तते द्वयोर्वचनैकवचने इत्याकारकं सूत्रम्। अतः सूत्रारंभ सामर्थ्यात् अन्यथा सूत्रमेव व्यर्थं स्यात् संख्याधिक्यं सर्वत्र स्यात्। यदि करणगते एकत्व विवक्षा क्रियते संप्रदानगते एकत्व विवक्षा द्वित्व विवक्षा सर्वत्रापि संख्यायाः आधिक्ये यतो हि सर्वाण्यपि सूत्राणि विभक्ति विधायकानि नियामकानि संप्रदाने एव प्रथमा कर्मण्येव द्वितीया करणे एव तृतीया सर्वत्रापि प्रातिपदिकार्थ सर्वत्रापि सौजस्वनिति सामान्य सूत्रेण विभक्ति उत्पत्तौ तत्तदर्थे सिद्धा पंचकं प्रातिपदिकार्थ पक्षे सिद्धा तानि तानि विभक्ति विधायकानि सूत्राणि व्यर्थीभूय च नियामकानि सर्वत्रापि नियंत्रणं यदि नियंत्रणं तर्हि संख्यायाः आधिक्यं सर्वत्रापि वर्तते। अतः संख्याधिक्ये प्रथमायाः असिद्धिः द्वयोर्वचनैकवचने इत्याकारकं सूत्रं व्यर्थं सद् ज्ञापयति यत् संख्याधिक्ये भी प्रथमा सोढव्या प्रथमा भविष्यति संख्याधिक्यं सोढव्यम् इति शेखरस्य अत्र रहस्यम्। अतएव शेखरकारः लिखति भवद्भिः ग्रन्थः द्रष्टव्यः। रामौ इत्यादौ संख्याधिक्ये प्रथमा तु इति शेखरस्य वाक्यम् अहं पठामि। रामौ इत्यादौ संख्याधिक्ये प्रथमा तु द्वयोकयोः इति एकवाक्यतया बोध्यम् इति शेखरस्य वाक्यं वर्तते। रामौ इत्यादौ संख्याधिक्ये प्रथमा तु बोध्यम् कथं द्वयोकयोर्वचनैकवचने इति एकवाक्यतया। तर्हि संख्याधिक्ये प्रथमा बोध्या कथं संख्याधिक्ये प्रथमा न प्राप्ता यदर्थम् उपायं करोति शेखरकारः तर्हि संख्याधिक्ये प्रथमा न प्राप्ता मात्रग्रहणात् इति मात्रग्रहणस्य प्रयोजनम् आसीत् संख्याधिक्ये प्रथमायाः अप्राप्तिः किन्तु संख्याधिक्यं सोढव्यम् इति आगतम्। इदानीम् एतत् सर्वं विचार्य प्रातिपदिकार्थ लिंग परिमाण वचन मात्रे इत्यत्र यद मात्र ग्रहणम तस्मिन् विषये स्वीयं मतम् अत्यन्तं सूक्ष्मं मात्र ग्रहण विषयकं मतम् इदानीं शेखरकारः उपस्थापयति। भवद्भिः ध्यानं देयं ग्रन्थे किं लिखितं ग्रन्थकारः कथयति मात्रग्रहणाभावे यदि सूत्रे मात्रग्रहणं न क्रियते प्रातिपदिकार्थ मात्रे नोच्यते केवलं प्रातिपदिकार्थे यथा कर्मणि द्वितीया इत्यत्र मात्रग्रहणं नास्ति तत्र मात्रग्रहणं विनापि कर्मण्यो द्वितीया इत्याकारकः अर्थः यथा आगच्छति मात्रग्रहणं विना एवकार पदं विना भवन्तः जानन्ति एव कर्मणि द्वितीया सूत्रस्य अर्थः कर्मण्यो द्वितीया कर्मणि द्वितीयैव कर्मण्यो द्वितीया इत्येकः पक्षः कर्मणि द्वितीयैव इति अपरः पक्षः कर्मण्यो द्वितीया इति एकः नियमः कर्मणि द्वितीयैव इति अपरः नियमः अग्रे विचारयिष्यते अर्थनियमः प्रत्ययनियमश्च। इदानीं यथा कर्मणि द्वितीया इत्यत्र एवकार ग्रहणं विना कर्मण्यो द्वितीया इत्याकारकः अर्थः आगच्छति तथैव प्रातिपदिकार्थ सूत्रे मात्र एवकार बोधक मात्र ग्रहणं विनापि प्रातिपदिकार्थे एव प्रथमा भविष्यत्येव तर्हि मात्र ग्रहणस्य एवकारस्य लाभः सुतरां सिद्धः किमर्थं मात्र ग्रहणम् इति प्रश्नः भवद्भिः मन्येऽहं सर्वैरेव भवद्भिः अवगतम् इदं मतम्।
कथम एवकारस्य लाभः प्रात् सौजसमौटिति सामान्येन सूत्रेण सर्वत्रापि कर्मादिषु अर्थेषु विभक्तिः सिद्धा किमर्थं कर्मणि द्वितीया नियमार्थं कीदृशः नियमः कर्मण्येव द्वितीया कर्मणि द्वितीयैव इत्याकारकौ द्वौ नियमौ वर्तेते तर्हि नियमवशात् एवकारः लब्धः यथा समासग्रहणकृत नियमवशात् समासस्यैव इति एवकारः लब्धः तथैव अत्रापि एवकारो नियमवशात् लब्धः कर्मणि द्वितीया यथा तथैव प्रातिपदिकार्थे प्रथमा इत्येव वक्तव्यं प्रातिपदिकार्थे प्रथमा तु सौजस्मौटिति सामान्येन सूत्रेण सिद्धा किमर्थं प्रातिपदिकार्थे इत्याकारकं सूत्रं व्यर्थीभूय नियन्त्रयति प्रातिपदिकार्थे एव अतः एवकारस्य मात्रार्थकस्य एवकारस्य लाभः सिद्धा किमर्थं सूत्रे एवकारबोधकं मात्रग्रहणम् इति प्रश्नः इदमेव तथ्यं शेखरकारः आदौ उपस्थापयति यदि एवं भूतः नियमः सर्वैः आदौ अवगम्यते तदा शेखरे प्रवेशो शेखरग्रन्थे अस्माकं सर्वेषां आञ्जस्येन प्रवेशो भविष्यति अतः शेखरकारः कथयति मात्रग्रहणाभावे तु यदि मात्रग्रहणाभावे कथं मात्रग्रहणस्य लाभः निरूपयति अहं केवलम् इदानीं वाक्यम् उच्चारयामि भवन्तः शृण्वन्तु शेखरकारः कथयति मात्रग्रहणाभावे शेखरस्य सम्पूर्णं तात्पर्यं मया उक्तम् इदानीं वाक्यमुच्यते मात्रग्रहणाभावे तु प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रे मात्रग्रहणं नापेक्षितं यथा कर्मणि द्वितीया मात्रग्रहणाभावः अत्रापि मात्रग्रहणाभावो वस्तु तर्हि कथमेव कारस्य लाभः यथा कर्मणि द्वितीया अत्रापि लिखति यथा मात्रग्रहणाभावे यथा कर्मणि द्वितीया इति नियमेन तर्हि कर्मणि द्वितीया इति नियमेन किमागच्छति कथं नियमः तर्हि सौजस्मौटिति सामान्यसूत्रेण प्रथमा सिद्धा कर्मणि अर्थे कर्मणि द्वितीया व्यर्थं सत् कर्मण्येव द्वितीया इति नियमेन तर्हि कर्मणि द्वितीया इति नियमेन नियमाकारः कर्मण्येव द्वितीया यद्यपि शेखरकारेण नियमस्य स्वरूपं निगदितं कर्मणि सत्त्वे एव द्वितीया न तु तदसत्त्वे अग्रे आगमिष्यति कर्मणि सत्त्वे एव द्वितीया न तु तद असत्त्वे इति नियमस्य स्वरूपं निगदितं शेखरकारेण तर्हि कर्मणि सत्त्वे एव द्वितीया यदा अहं पठन् आसं सम्पूर्णानन्द संस्कृत विश्वविद्यालये येषां पार्श्वे अस्य ग्रन्थस्य तत्र घण्टिका आसीत् तत् निरूपणप्रसङ्गे मया तस्मिन् काले मया प्रश्नः कृतः तर्हि नियमे सति ग्रहणस्य कोपयोगः कर्मणि सत्त्वे एव द्वितीया न तु तदसत्त्वे तर्हि सति पदोपादानं नियमे किमर्थं मया विद्यार्थी जीवने पठन काले एव एतादृशः प्रश्नः गुरूणां समीपे उपस्थापितः आसीत् तर्हि तत्र सर्वेपि अन्येपि छात्राः विद्वांसः आसन् सर्वे चकिताः बभूवुः किन्तु तस्मिन् काले अस्माकं गुरवः उत्तरं दत्तवन्तः अत्यन्तं प्रतिभावैलक्षण्येन उत्तरं दत्तवन्तः तैरुक्तम् इदानीं सावधानेन श्रोतव्यं गुरुचरणैः किमुक्तं तस्मिन् काले प्रातिभवैलक्षण्येन उक्तं प्रतिभायाः महद्वैलक्षण्यम् आसीत् पंडितप्रवराः अस्माकं गुरवः राममनोहरमिश्रमहाभागाः तैः किमुक्तं तैरुक्तं भवद्भिः सम्यक्तया प्रश्नः उपस्थापितः कर्मणि द्वितीया कर्मण्येव द्वितीया इत्येव नियमः वक्तव्यः कर्मणि सत्येव द्वितीया इति कथनस्य कोपयोगः सति पदोपादानस्य किं प्रयोजनं मया प्रश्नः कृतः आसीत् तैरुक्तं सम्यक् भवद्भिः प्रश्नः कृतः तर्हि प्रतिभावैलक्षण्येन तैः किम् उत्तरितं तैः उत्तरितं कर्मणि इत्यत्र सति सप्तमी वर्तते तर्हि कर्मणि द्वितीया इत्यत्र कर्मणि इत्यत्र सति सप्तमी विद्यते यथा औपश्लेषिकी सप्तमी वैषयिकी सप्तमी अभिव्यापकी सप्तमी तथैव सति सप्तमी अपि भवति यथा न्यायग्रन्थे आगता रूपरहितत्वे सति तर्हि न्यायबोधिन्यामुक्तं सति सप्तम्याः विशिष्टार्थकतया रूपरहितत्व वैशिष्ट्यं च सामानाधिकरणेन एतद् न्यायबोधिनी टीकायामुक्तं तर्हि सति सप्तम्याः विशिष्टार्थकतया तत्र न्यायबोधिनीकारोऽपि ब्रवीति अतः सति सप्तमी इति वर्तते कर्मणि द्वितीया
तर्हि तामेव सप्तमीं द्योतयितुं सति पदोपादानम्। यदि सति पदोपादानं न स्यात् तदा शंका स्यात् अत्र कस्मिन् अर्थे सप्तमी औपश्लेष की वा अभिव्यापकी वा वैषयिकी वा इति संदेहः आगच्छेत्। सः संदेहः न स्यात् और एवं च सति सप्तमी वर्तते रूपरहितत्वे सति इतिवत्। यथा न्यायबोधिन्यां वायोर्लक्षण निरूपण प्रसंगे रूपरहितत्वे सति इत्याकारक सति पदोपादानं सति सप्तम्यां सति सप्तमीं बोधयितुं तथैव कर्मणि सत्त्वे इत्यत्र सति सप्तमीं बोधयितुं सति पदोपात्तं वर्तते शेखरकारेण उपात्तम् इति गुरवः तदानीम् उत्तरं दत्तवन्तः प्रातिभवैलक्षण्येन। तर्हि यथा परम्परम् अहं ब्रवीमि, यथा परम्परं परम्परायाः उच्छेदः अस्माभिः न क्रियते। अतः गुरुपरम्परातः एतावदुत्तरम् अस्माभिः अधिगतं प्राप्तं तमेव उत्तरं भवतां पुरतः मया उपस्थाप्यते। तर्हि इदानीं ज्ञातं कर्मणि सत्येव द्वितीया इत्यत्र सतिपदोपादानं किमर्थं सति सप्तमीं बोधयितुम् औपश्लेष इत्यादि सप्तमीं व्यावर्तयितुं सति सप्तमीं बोधयितुं च अत्र सति पदोपादानं नियमस्वरूपे वर्तते शेखरेण उक्तम् अग्रे आगच्छति। इदानीं शेखरकारः कथयति कर्मणि द्वितीया इत्यत्र नियमेन कर्मण्येव कर्मणि सत्येव द्वितीया इति एवकारः यथा लब्धः। यदि लब्धः तर्हि नियमे यत्र कुत्रचित्र नियमसूत्रं भवति तर्हि नियमसूत्रेण समागतः यः नियमः तेन नियमेन किमपि व्यावर्त्यं भवति। यदि किमपि व्यावर्त्यं न मिलति तदा नियमस्य सर्वथा वैयर्थ्यम्। व्यावर्त्यमन्तरा नियमः न भवितुम् अर्हति। यथा समासस्यैव अर्थवद्धातुरप्रत्ययः प्रातिपदिकमिति सूत्रेणैव समासस्य प्रातिपदिक संज्ञा सिद्धा सिद्धायां संज्ञायां सत्यां कृतद्धित समासाश्च सूत्रस्थं समासग्रहणं व्यर्थीभूय नियन्त्रयति नियमयति। यत्र संज्ञाते पूर्वो भागः पदं चेत् तस्य प्रातिपदिक संज्ञा चेत् समासस्यैव एतस्य व्यावर्त्यं किं तेन वाक्यस्य न। यथा तेन वाक्यस्य न इति समासस्य इत्याकारकस्य नियमस्य व्यावर्त्यं तथैव कर्मण्येव द्वितीया इत्याकारकस्य नियमस्य व्यावर्त्यं किम्। एवकारेण किं व्यावर्त्यते नियमेन किं व्यावर्त्यते। तदा शेखरकारः लिखति यत् कर्मणि द्वितीया इति नियमेन कर्मत्व इति नियमेन कर्मत्वाज्ञान समानाधिकरण समानकालिक अर्थांतरस्य व्यावृत्तिः ग्रन्थः अस्माभिः दृष्टः। तर्हि कर्मण्यो द्वितीया इति नियमेन कर्मत्वज्ञान समानाधिकरण अर्थांतरस्य व्यावृत्तिः। यत्र कर्मत्वं तिष्ठति एवं च अन्यत् किमपि तिष्ठति तदा कर्मत्व समानाधिकरणम् अर्थांतरं भवति। तर्हि कर्मण्यो द्वितीया इति कथनेन कर्मत्व समानाधिकरण अर्थांतरस्य व्यावृत्तिः। कर्मत्व ज्ञान समानाधिकरण अर्थांतरस्य व्यावृत्तिः न तु कर्मत्व ज्ञान समकालिक अर्थांतरस्य कर्मत्व ज्ञान समानकालिक अर्थांतरस्य व्यावृत्तिः। तर्हि कर्मत्वाज्ञान श्रूयताम्। इदानीं किमपि अन्यत् जातं। कर्मण्यो द्वितीया इति कथनेन कर्मत्व अज्ञान इत्याकारकः पाठः। कर्मत्व ज्ञान इति पाठो नास्ति, अतएव मनसि सन्देहः आगतः आसीत्। कर्मत्वाज्ञान समानकालिक अर्थांतरस्य व्यावृत्ति। कर्मत्वाज्ञान इत्यस्य अर्थः कर्मत्वाभाव समानाधिकरणम् अर्थांतरं व्यावर्त्यं केन कर्मण्यो द्वितीया इति नियमेन। तर्हि कर्मत्वाभाव समानाधिकरणं यदर्थांतरं यत्र कर्मत्वाभाव समानाधिकरणम् अर्थांतरं तत्र कर्मणि द्वितीया सूत्रं न प्रवर्तते। यथा रामः बाणेन बालिनं जघान। रामः बाणेन बालिनं जघान इति वाक्ये बाणेन इत्यत्र करणत्वं विद्यते। कर्मण्यो द्वितीया इति कथनेन कर्मण्यो द्वितीया इति कथनेन यद्यपि पंचकं प्रातिपदिकार्थपक्षे कर्मत्वादिकम् अपि तत्र भाषते
किंतु तत्र करणत्वमपि भासते तर्हि करणत्वं भासते कर्मत्वं तदानीं नास्ति यदा जघान क्रिया उच्यते तर्हि हनन क्रिया निरूपितम् इदानीं करणत्वं कर्मत्वं नास्ति अतः कर्मत्वस्य अभावः तर्हि कर्मत्वाभाव समानकालिक कर्मत्वाभाव समानाधिकरण अर्थान्तरं करणत्वादिकं जातं तत्र द्वितीयायाः व्यावृत्तिः तस्मात् कर्मण्यो द्वितीया इति वाक्येन कर्मत्वाभाव समानकालिक अर्थान्तरस्य व्यावृत्तिः कर्मत्व समानकालिक अर्थान्तरस्य व्यावृत्तिः न भवति यत्र कर्मत्वमपि तिष्ठति अन्यदपि किमपि तिष्ठति तस्य व्यावृत्तिः न भवति यत्र कर्मत्वं न तिष्ठति अन्यत् तिष्ठति तत्र व्यावृत्तिः भवति तर्हि कर्मत्वाभाव समानाधिकरण अर्थान्तरं व्यावर्तते कर्मत्व समानाधिकरण अर्थान्तरस्य व्यावृत्तिः न भवति इति दृष्टान्ततया उच्यते ग्रन्थकारेण कर्मत्व समानकालिकम् अर्थान्तरं क्वा स्थिति कर्मत्वाभाव समानकालिक अर्थान्तरं क्वा स्थिति तर्हि कर्मत्वाभाव समानकालिकम् अर्थान्तरं वर्तते ग्रामादायाति बाणेन हतः इत्यादिषु स्थलेषु कर्मत्वाभाव समानकालिकम् अर्थान्तरं यस्मिन् काले कर्मत्वाभावः तस्मिन् काले करणत्वादिकं तिष्ठति अतः उभयोः सामानाधिकरणस्य सत्त्वात् कर्मत्वाभाव समानकालिकम् अर्थान्तरं तत्र वर्तते अतः तत्र व्यावृत्तिः तत्र द्वितीया न भवति कर्मण्यो द्वितीया न तु करणादिषु एवञ्च यत्र कर्मत्वम् अपादानत्वं करणत्वम् एवं समानकालिकं अर्थान्तरं वर्तते सामानाधिकरण्यम् उभयोः अर्थयोः कर्मत्व करणत्वयोः अपादानत्वयोर्वर्तते तत्र व्यावृत्तिः न भवति तत्र द्वितीयायाः नैव व्यावृत्तिः यथा क्वास्ति यत्र कर्मत्वमपि तिष्ठेत् अन्यदपि किमपि तिष्ठेत् तदुदाहरणं किं यदि कर्मत्व समानकालिकम् अर्थान्तरं न मिलिष्यति तदा व्यावर्त्याभावस्य प्रसङ्गः स्यात् सर्वथा व्यावर्त्यमेव अप्रसिद्धं स्यात् तर्हि कर्मत्व समानकालिक अर्थान्तरस्य व्यावृत्तिः न भवति कर्मत्वाभाव समानकालिकस्य अर्थान्तरस्य व्यावृत्तिः तर्हि कर्मत्व समानकालिकम् अर्थान्तरं क्व मिलिष्यति तदा ध्यानं देयं गां दोग्धिपयः इत्यस्मिन् वाक्ये अपादानत्वम् अविवक्षितं वर्तते गोपदार्थे कर्मत्वं च विवक्षितं वर्तते किंतु तत्र अपादानत्व विवक्षायां पंचमी आगच्छति गो दोग्धिपयः कर्मत्व विवक्षायाम् अकथ्यं च सूत्रेण कर्म संज्ञायां सत्यां गां दोग्धि किंतु अपादानत्व शक्तिः अपादानत्वमपि तत्र वर्तते केवल विवक्षायाः अभावः अपादानत्वमपि वर्तते कर्मत्वमपि वर्तते तत्र कर्मत्वमपि तिष्ठति अपादानत्वमपि तिष्ठति यदि अपादानत्वं न स्यात् तदा कथम् अपादानत्वं विवक्षितं स्यात् अतः कर्मत्वपादानत्वयोः उभयोः अर्थयोः सामानाधिकरण्यं वर्तते कर्मण्यो द्वितीया इति कथनेन कर्मत्व समानकालिकं यद् अर्थान्तरम् अपादानत्वं तस्य व्यावृत्तिः न क्रियते इति नियमेन तर्हि कर्मत्व समानाधिकरणम् अर्थान्तरं वर्तते अपादानत्वम् अतः गोपदार्थे कर्मत्वम् अपादानत्वम् उभयोः सामानाधिकरण्यम् अतः एतस्य अर्थान्तरस्य व्यावृत्तिः न भवति यदि द्वितीयायाः व्यावृत्तिः न भवति कर्मत्व समानकालिक अर्थान्तरे तदा द्वितीया सिद्ध्यति अतः गाम् इत्यत्र कथ्यं च द्वितीया सिद्ध्यति यदि कर्मण्यो द्वितीया इति कथनेन कर्मण्येव द्वितीया यत्र केवलं कर्मत्वं स्यात् तत्रैव द्वितीया स्यात् तदा गां दोग्धिपयः इत्यत्र केवलं कर्मत्वं नास्ति अपादानत्वमपि तिष्ठते तत्र द्वितीया न स्यात् अतः कर्मत्व समानकालिकम् अर्थान्तरं न एतस्य नियमस्य व्यावर्त्यम् कर्मत्वाभाव समानकालिकम् अर्थान्तरम् एतस्य नियमस्य व्यावर्त्यम् अतः ग्रामादागा आयाति बाणेन हतः विप्राय गां ददाति इत्यत्र इदमेव व्यावर्त्यं न गां दोग्धिपयः इति व्यावर्त्यम् अतएव द्वितीया सिद्धा भवति इति दृष्टान्ततया उक्तं शेखरकारेण यथा कर्मणि द्वितीया एतत् सर्वं भवति तथा प्रातिपदिकार्थेपि यतो हि कर्मणि द्वितीया इत्यत्रापि एवकारस्य लाभः व्यर्थं सत् एवकारः लभ्यते तथैव सौजस्मरूत्रेण प्रातिपदिकार्थे प्रथमा सिद्धा प्रातिपदिकार्थे प्रथमा विधायकं सूत्रं व्यर्थं सत् अत्रापि नियामकं यत् प्रातिपदिकार्थे एव प्रथमा कर्मणि द्वितीया इतिवत्
यदि तर्हि प्रातिपदिकार्थे एव प्रथमा इति कथनेन कस्य व्यावृत्तिः? तत्र तु कर्मत्वाभाव समानाधिकरणार्थान्तरस्य व्यावृत्तिः आसीत्। यदि उच्यते यथा कर्मत्वाभाव अर्थान्तरस्य करणत्वादेः व्यावृत्तिः कर्मण्यो द्वितीया, तथैव यदि प्रातिपदिकार्थत्वाभाव समानाधिकरण अर्थान्तरस्य व्यावृत्तिः से चेत् तदा भाव समानाधिकरण अर्थांतरम क्वचित न मिलिष्यति कुत्रापि सर्वत्र प्रातिपदिकार्थस्य सत्वात्। यथा कर्मत्वाभाव समानाधिकरण अर्थांतरम बाणेन इत्यत्र आसीत्, कर्मत्वाभाव समानाधिकरण अर्थांतरम अस्वाद् इत्यत्र आसीत्, कर्मत्वाभाव समानाधिकरण अर्थांतरम विप्रायगाम इत्यत्र आसीत्, किंतु प्रातिपदिकार्थत्वाभाव समानाधिकरणं क्वापि नास्ति। यतो हि कटम इत्यत्र अर्थांतरम तिष्ठति कर्मत्वं, किंतु प्रातिपदिकार्थः अपि तत्र तिष्ठति। अतः प्रातिपदिकार्थत्वाभाव समानाधिकरण अर्थांतरस्य अप्रसिद्ध्या प्रातिपदिकार्थे एव प्रथमा इति नियमेन व्यावृत्तिः कस्येति आदौ विचार, अन्यथा नियमस्य वैयर्थ्यम्। व्यावर्त्यस्य सर्वथा अप्रसिद्धत्वात्। यदि व्यावर्त्यम् अप्रसिद्धं तदा नियमः सर्वथा व्यर्थो भवति। यदि तेन वाक्यस्य न इति व्यावर्त्यं न स्यात् तदा समासग्रहणकृत नियमः सर्वथा असङ्गतः स्यात्। तथैव प्रातिपदिकार्थे इति एव कार्येण कस्य व्यावृत्तिः? कर्मणि द्वितीयावद् प्रातिपदिकार्थत्वाभाव समानाधिकरण अर्थांतरं न क्वचित् मिलिष्यति, सर्वत्र प्रातिपदिकार्थस्य सत्वात्, तस्मात् व्यावर्त्यं किं? तदा शेखरकारः कथयति किं व्यावर्त्यम् एतावत् स्यात् अनर्थकेभ्यः प्रथमा न स्यात्। यदि प्रातिपदिकार्थे एव प्रथमा न तु अनर्थके, यदि एवम् उच्यते विचारयन्तु। प्रातिपदिकार्थे एव प्रथमा न तु अनर्थके, अनर्थके प्रातिपदिकार्थः नास्ति, किन्तु अनर्थके प्रथमा इष्टा न वा इति विचारः कर्तव्यः। अनर्थकाः के भवन्ति? निपाताः। पादपूर्णार्थकाः च तु वै हा एवं भूताः निपाताः सर्वथा अनर्थकाः। केवलं पादपूर्णा एते भवन्ति, एतेषां निपातानां कश्चिदपि अर्थो नास्ति। अतः अनर्थके निपाते प्रथमा न स्यात्, प्रातिपदिकार्थे एव प्रथमा इति कथनेन इति नियमेन एव कार्येण अनर्थकस्य निपातस्य व्यावृत्तिश्चेत् तदा व्यावर्त्यं प्रसिद्धं नियमः समीचीनः। यदि उच्यते तदपि न वक्तव्यं। कथम? अनर्थके निपाते प्रथमा इष्टा, अनर्थकेपि निपाते प्रथमा इष्टा। यदि अनर्थकेपि निपाते प्रथमा इष्टा तदा व्यावर्त्यं किम्? व्यावर्त्यस्य अप्रसिद्धत्वात् नियमस्वरूपम् असंगतम्। तर्हि अनर्थके निपाते प्रथमायाः प्रयोजनं किं जेन व्यावर्त्यं न स्यात्? तर्हि कथयति एकं पद्यम् अस्मर्यते, वाक्यं वा स्मर्यते, कुत्रचित् लिखितं नास्ति, किन्तु गुरुभिः एवम् उक्तमासीत् यद् अनर्थके निपाते यदि प्रथमा इष्टा तर्हि फलं क्वास्ति। तैरुक्तं यत् धार्मिकोऽसि त्वा सुखं प्राप्नोति इति वाक्यं गुरुणा कदाचित् वाक्यं निर्दिष्टमासीत् गुरु। तर्हि सुखं प्राप्नोषि त्वा धार्मिकोऽसि त्वा सुखं प्राप्नोति इति वाक्यं श्रूयताम्। धार्मिकोऽसि त्वा सुखं प्राप्नोति, अत्र प्रथमा इष्टा। कुत्र इष्टा? धार्मिकोऽसि वै त्वा सुखं प्राप्नोति इति वाक्यं। धार्मिकोऽसि वै त्वा सुखं प्राप्नोति। त्वं धार्मिकोऽसि वै त्वा सुखम प्राप्नोति। तुम धार्मिक हो इसलिए सुख तुमको प्राप्त होता है निश्चय रूप से। वै इत्याकारकम निपातः वर्तते केवलं पादपूर्णाय। धार्मिकोऽसि वै त्वा सुखम प्राप्नोत्यत्र वै इति अनर्थकम्। तरी अनर्थकस्य अनर्थके निपाते भी प्रथमा इष्टा वर्तते। यदि प्रथमा वै इत्यत्र न स्यात्
धार्मिकोऽसि वै त्वा सुखम प्राप्नोति इति वाक्ये वै इति अनर्थकं निपातः। यदि अनर्थके निपाते प्रथमा नागता स्यात् तदा सपूर्वायाः प्रथमायाः विभाषा इति सूत्रस्य प्रवृत्ति न स्यात्। एतस्य सूत्रस्य अप्रवृत्तौ त्वाम् इत्यस्य स्थाने त्वा आदेशः अन्वादेशः न स्यात् विकल्पेन। सपूर्वायाः प्रथमायाः यदि इस्मदस्मदोः शब्दयोः पूर्वं किमपि प्रथमान्तं पदं भवति तदा द्वितीयान्त षष्ठ्यन्त चतुर्थ्यन्तादि शब्दयोः इस्मदस्मदोः विभक्त्यन्तस्य स्थाने त्वा मा ते मे इत्यादयः आदेशाः भवन्ति इति सपूर्वायाः प्रथमायाः विभाषा इति सूत्रस्य अर्थः। प्रथमान्तस्य पूर्वस्य सत्वे इस्मदोः अस्मदोः स्थाने त्वा मा वाम नौ एवं भूताः अन्वादेशे एवं भूता आदेशाः भवन्ति विकल्पेन। तर्हि वै इत्यत्र प्रथमान्तम् आदौ वर्तते। कस्य आदौ? त्वाम् इत्यस्मात् शब्दात् आदौ आदेश प्रथमान्तं वर्तते। किं? वै। यद्यपि वै इत्याकारकं निपातपदम् अनर्थकम्, अनर्थकेऽपि निपाते प्रथमा आगच्छति। यदि आगच्छति प्रथमा तदा आदौ प्रथमान्तं भवति। प्रथमांत पूर्वकम युष्मद अस्मद शब्द घटितम द्वितीयांतम त्वामिति तस्य स्थाने त्वादेशः। अतः इदं वाक्यं साधु भवति यद्धार्मिकोऽसि वै त्वा सुखम प्राप्नोति। अतः अनर्थके निपाते प्रथमा इष्टा न प्रातिपदिकार्थे एव प्रथमा इति कथनेन अनर्थक व्यावृत्तिः अनर्थकस्यापि व्यावृत्तिः न करणीया। प्रातिपदिकार्थत्वाभाव समानाधिकरण अर्थांतरस्य अप्रसिद्धिः सर्वत्र प्रातिपदिकार्थत्व समानाधिकरण अर्थांतरमेव मिलिष्यति। न इदमपि व्यावर्त्यं न वा अनर्थक निपात पदं व्यावर्त्यं सर्वथा किं व्यावर्त्यं व्यावर्तस्य प्रसिद्ध्या प्रातिपदिकार्थे एव प्रथमा इति नियमः कथं भविष्यति इति शेखरेण आदौ सर्वम् उपात्तम्। इदानीं अवलोकयन्तु भवन्तः। शेखरम् अहं पठामि, मया सर्वम् उपपादितं। तर्हि शेखर पंक्तिम् अहम् अतएव वदामि यद् भवन्तः शृण्वन्तु, कदाचित् अन्वये भवतां तावत् संशयः न स्यात्। तर्हि शेखरकारः कथयति यथा कर्मणि द्वितीया इति नियमेन कर्मत्वाज्ञान समानकालिक अर्थान्तरस्य व्यावृत्तिः न कर्मत्व समानकालिक अर्थान्तरस्य अतएव कामदोग्धिपयः इत्यादौ अपादानत्वबोधेपि द्वितीया सिद्धा। मया उक्तमेव कर्मत्व समानकालिकम् अर्थान्तरं व्यावृत्तं न भवति। तर्हि गामदोग्धिपयः इत्यत्र गोपदार्थे कर्मत्वमपि अस्ति अपादानत्वमपि अस्ति। अतः कर्मत्व ज्ञान समानकालिक अर्थान्तरस्य अपादानत्वस्य सत्त्वे व्यावृत्तिः न भवति, अपि तु कर्मत्व अज्ञान समानकालिकं यदर्थान्तरं करणत्वादिकं तस्यैव व्यावृत्तिः यथा। एवंच कर्मणि सत्येव द्वितीया न तु तद असत्वे इति नियमाकारः। मया पूर्वमेव उक्तं सति सत्यमिति द्योतयितुम् अत्र सति पदोपादानं। तथा च यथा कर्मणि द्वितीया इति नियमः आगच्छति, यतो हि कर्मणि द्वितीया सूत्रं व्यर्थं सत् नियमेति सौजस्मौलिति सामान्येन सर्वत्र सिद्धौ कर्मणि द्वितीया यथा सूत्रं व्यर्थं नियामकं तथा अनेनापि इत्यस्य अर्थः प्रातिपदिकार्थलिंग परिमाण वचन मात्रे प्रथमा इत्यनेनापि। अत्र कीदृशः नियमः? प्रातिपदिकार्थ सत्त्वेव प्रथमा न तु तदसत्त्वे। यथा कर्मणि सत्त्वेव द्वितीया न तु तदसत्त्वे। यदि एवं नियमः क्रियते प्रातिपदिकार्थ सत्त्वेव न तु तदसत्त्वे, तर्हि प्रातिपदिकार्थ असत्त्वं न क्वचित् मिलिष्यति। सर्वेष्वपि प्रातिपदिकेषु प्रातिपदिकार्थस्य सत्त्वात्। तर्हि प्रातिपदिकार्थ सत्त्वेव प्रथमा न तु तदसत्त्वे इति नियमाकारेण प्रातिपदिकार्थस्य सर्वत्र सर्वेषु स्थलेषु सत्त्वात् प्रातिपदिकार्थ असत्व रूपस्य व्यावर्त्यस्य अप्रसिद्ध्या प्रातिपदिकार्थ सत्त्वे प्रथमा इति नियमः असंगतः। एवंच यदि उच्येत यत्पूर्वं मया उक्तम् अनर्थक निपातेभ्यः प्रथमा नैव स्यात्, प्रातिपदिकार्थे एव प्रथमा इति नियमस्य व्यावर्त्यम् अनर्थक निपात पदं तत्र प्रथमा न स्यात्,
तदपि न वक्तव्यम कथम यदि अनर्थक निपाते प्रथमा न स्यात् तदा अनर्थक निपात समभिव्याहारे सपूर्वायाः प्रथमायाः विभाषा इति शास्त्रस्य प्रवृत्तिः धार्मिकोऽसि वै सुखं प्राप्नोति इत्याकार के वाक्ये न स्यात् तदा त्वामित्यस्य स्थाने त्वा आदेशः न स्यात् तस्मात् प्रातिपदिकार्थ सत्वेव प्रथमा एतस्य नियमस्य नास्ति किमपि व्यावर्त्यम् तरी नियमः असंगतः तस्मात् नियमः असंगतः अतः कीदृशः नियमः कर्तव्यः तर्हि अभीष्टं विवक्षितम् अभीप्सितं मनः ईप्सितं नियमस्वरूपं कथयितुं सूत्रे मात्र ग्रहणं विचारणीयम् कर्मणि द्वितीया इत्यत्र नियमः आगच्छति प्रातिपदिकार्थे सत्वेव प्रथमा इति नियमे व्यावर्त्यस्य प्रसिद्ध्या नियमः न भवति तर्हि नियमः अवश्यं करणीयः तर्हि कीदृशः नियमः करणीयः तर्हि अभीप्सित विवक्षित नियमः यथा स्यात् तदर्थं मात्रग्रहणं मात्रग्रहण बलात् यतो हि मात्र पदस्य लाभः सिद्धः आसीत् मात्रग्रहणं व्यर्थं सत् किं करोति अभीप्सितं नियमं करोति अभीप्सित नियम करणाय सूत्रे मात्रग्रहणं कृतं वर्तते अतएव आदौ शेखरेण किमुक्तं मात्रग्रहणाभावे अग्रे किमुच्यते तत्सत्त्वे मात्रग्रहण सत्त्वे तत्सत्त्वे इत्यस्य अर्थः मात्रग्रहण सत्त्वे मात्रग्रहणाभावे प्रातिपदिकार्थ सत्त्वेव प्रथमा नियमः व्यर्थः अतः मात्रग्रहणं करणीयं जेन नियमः अनुकूल नियमः अभीप्सित नियमः इष्टः नियमः आगच्छेत् अतएव मात्रग्रहणं यथा पतिः समासे एव इति एवकारः किमर्थः इष्टतो अवधारणार्थकः तत् एवमेव प्रातिपदिकार्थे एव मात्रेव इत्यस्य अर्थः एव प्रातिपदिकार्थे एव अत्र एवार्थक मात्र से किं प्रयोजनम् इष्टतो अवधारणार्थकः इष्टतो इष्टस्य नियमस्य करणाय मात्रग्रहणं यदि कदाचित् कश्चित् विद्वान् कदाचित् कुत्रचित् एवं प्रक्षेत् यत् प्रातिपदिकार्थ मात्रेति सूत्रे मात्रग्रहणस्य प्रयोजनं किं तदा सर्वैः विद्वद्भिः सिद्धान्तरीत्या एवं वक्तव्यं यत् मात्रग्रहणस्य प्रयोजनम् अभीष्ट नियम सिद्ध्यर्थम् मात्रग्रहणं वर्तते अभीष्टस्य नियमस्य सिद्धिः यथा स्यात् तदर्थमेव मात्रग्रहणम् इति सिद्धान्तरीत्या सर्वैरेव वक्तव्यम् इति शेखरकारेण तर्हि सिद्धान्तः अत्र उपस्थापितः तत्र अभीष्ट नियमस्वरूपम् अभीप्सितं नियमस्वरूपं किमस्ति अग्रे अस्माभिः प्रतिपादयिष्यते यतो हि अत्र अवसरः अत्रैव समाप्तः अत्रैव अहं समापयामि सर्वान् नमस्करोमि धन्यवादाः।